व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतवृषदैरंशभृत्प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। एतस्मिन् संस्कृत शौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सर्वे समुपस्थिताः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति पटलस्य संस्थापकः व्यवस्थापकश्च डॉक्टर राजकुमारः समेषाम् एतस्मिन् महाभाष्य व्याख्याने स्वागतं वर्तते। ह्यस्तने भगवता भाष्यकारेण यत् प्रति अस्माभिः व्याख्यातं वर्तते इयं भाष्यपङ्क्तिः यत् एवम् इहापि समानायाम् अर्थावगतौ शब्देनापशब्देन च धर्मनियमः क्रियते शब्देनैव अर्थः अभिधेयः नापशब्देन एवं क्रियमाणि अभ्युदयकारी भवति इति। अत्र भगवता भाष्यकारेण प्रतिपादितं समानायाम् अर्थगतौ शब्देन अपशब्देन च। अत्र एतस्मिन् विषये विवादः वर्तते। शब्दाः अर्थवाचकाः साक्षात् वर्तन्ते आयुस्थित परम्परया वर्तन्ते। एतस्मिन् विषये तत्र भूयान् विचारः दार्शनिकेषु विद्यते। तत्र तावत् भगवान् भर्तृहरिः यः एतस्य विषये सम्यक् प्रतिपादितं सः तत्र वाक्यपदीये कथितवान् यत् एवं साधौ प्रयोक्तव्ये योपभ्रंशः प्रयुज्यते तेन साधुव्यवहितः कश्चिदर्थो विधीयते पारम्पर्यादपभ्रंशा विगणेषु धातृषु प्रसिद्धिमागतायेषु तेषां साधुरवाचकः दैवी वाग्व्यकीर्णेयमशक्तैरभिधातृभिः अनित्यदर्शिनां तस्मिन् वादे विद्युविपर्ययः। अर्थात एते ये अपभ्रंश शब्दाः सन्ति ते वस्तुतः साक्षात् बोधकाः न भवन्ति। तत्र ते साधुष्वनुमाने प्रत्योत्पत्तिः तादात्मगम्य शब्दार्थस्य प्रकाशकः अर्थात् साधूनां असाधु शब्दं श्रुत्वा तेन साधु शब्दस्य स्मरणं भवति तदा बोधः। एवं रूपेण कश्चन विचारः अन्येषां तार्किकादीनां भर्तृहरिणा अत्र प्रकाशितम्। अपभ्रंश शब्दाः कथं भवन्ति इति विषये तत्र कथयन्ति शब्दः संस्कारहीनो यो गौरिति प्रयुक्षते तमभ्रंशमिच्छन्ति विशिष्टार्थनिवेशिनम्। अर्थात यह शब्दः संस्कारहीनः गौः इति वक्तव्ये गावी गोणा गोपा कलिका इत्यादि कम यत्किंचित् ब्रवीति तम शब्दं तत्र जनाः अपभ्रंशः इति कथयन्ति। एवमेव तत्र सर्वे शब्दाः वर्तन्ते ते शब्दाः शब्दत्वेन अर्थात् साधु शब्दत्वेन तेषां ग्रहणं न भवति किन्तु तेषां तत्र वाचकत्वं वैयाकरणैः स्वीक्रियते। अन्ये तु नशिष्टैरनुगम्यन्ते पर्यायविसाधवात् ते यतः स्मृतिशास्त्रेण तस्मात् साक्षात् अवाचकः इति कृत्वा तत्र भर्तृहरिः तेषां साधुत्वं निरस्यति। किन्तु तेषां विषये बोधः कथं भवति तर्हि साधु शब्द व्यवधान अर्थात् साधु से स्मरणेन इति वक्ति।
किंतु अग्रे पुनः स एव वक्ति ये शब्दाः परंपरया अपभ्रंश शब्दाः ये शब्दाः परंपरया प्रसिद्धिं प्राप्तवन्तः सन्ति तेषां वाचकः स एव शब्दः भवति साधु शब्दः न भवति पारंपर्यादभ्रंशा विगणेषु अभिधातृषु प्रसिद्धिमागता येषु तेषां साधु अवाचकः एवं रूपेण भर्तृहरि अपशब्द शब्दानामपि तत्र अर्थबोधकत्वं स्वीकरोति एवं तत्र भेदः कः वर्तते शब्दानाम् अपशब्दानां तत्र भेदः वर्तते यत् साधु शब्द प्रयोगे तत्र धर्मः भवति असाधु शब्द प्रयोगे अधर्मः भवति इति तत्र भाष्यकारेण पूर्वं तत्र प्रतिपादितम् अग्रे अपि प्रयोगे धर्मः आहोष्यत् ज्ञाने धर्मः अस्तु अथवा प्रयोगे धर्मः एवं रूपेण अग्रे भी विचारः भाष्ये भविष्यति। तो एवं रीत्या प्रतिपादनं विधाय तत्र भर्तृहरिः अग्रेपि कथयति उभयेषाम् अविच्छेदात् अन्य शब्द विवक्षया योन्यः प्रयुज्यते शब्दः न स अर्थस्य अभिधायकः अर्थात अन्य शब्द विवक्षा यो अन्य शब्दः प्रयुज्यते सः अर्थस्य अस्य अर्थस्य विधायकः न भवति। तो यथा अन्य शब्द विवक्षा यह अन्य शब्दः प्रयुज्यते स अर्थस्य विधायकः न भवति एवमेव तत्र साधु शब्द प्रयोगे असाधु शब्द प्रयोगेपि यस्य शब्दस्य साधु शब्दः क्वचित् प्रसिद्धः एव नास्ति तस्मिन् विषये स असाधु शब्द अर्थात् अभ्रंश शब्दः एव प्रयुज्यते एवं रूपेण कश्चन विचारः तत्र दत्तः वर्तते। नागेशभट्टेन मञ्जूषायामपि सम्यक् प्रतिपादितं नागेशभट्टेनापि अपशब्द शब्दानां तत्र अपशब्द शब्देषु तत्र शक्तिं स्वीकरोति केवलं साधु शब्दानां व्युत्पत्तिर्भवति अतएव साधु शब्दानां प्रकृति प्रत्ययेन ज्ञानार्थं व्याकरण शास्त्रं विद्यते तं सर्वं मनसि कृत्यैव भाष्यकारः वदति समानायाम् अर्थावगतौ शब्देन अपशब्देन च धर्म नियमः क्रियते शब्देनैव अर्थः विधेयः नापशब्देन। तो अत्र एवं चेदुच्यते तर्हि ये ग्राम्याः सन्ति ये तत्र संस्कृत शब्दान् न शिक्षितवन्तः तेषां सर्वदै अधर्म एव स्यात् किम्। तो एतस्य तात्पर्यं यः शब्द तत्र शब्दानां अपशब्दानां तत्र प्रयोगे धर्मः अधर्मो वा एतस्य निर्णयः कथं स्यात्। यद्यपि अत्र भाष्यकारः यत् कथयति शब्देनैव अर्थः अविधेयः नापशब्देन एवं क्रियमाणम् अभ्युदयकारी भवति अर्थात शब्द प्रयोगेण धर्मः भवति अभ्युदयकारी भवति किंचित अपूर्वम् उत्पद्यते किंतु अपशब्द प्रयोगेण कश्चन अधर्मः न भवति। अतः यतो हि अधर्मस्य चर्चैव नात्र कृता वर्तते यद्यपि पूर्वं यथा शब्द ज्ञाने धर्मः तथैव अवशब्द ज्ञाने अधर्मः एवं रूपेण कश्चन विचारः पूर्वम् आगतः यस्तु प्रयुक्ते इति विषये अग्रेपि तत्र विचारः भविष्यति किंतु अधुना यत् वर्तते तेन ज्ञायते यत् साधु शब्द प्रयोगे ज्ञाने धर्मः वर्तते साधु शब्द प्रयोगे तत्र तावत् अभ्युदयकारी भवति किंतु अपशब्द ज्ञाने न धर्मः भवति न च अधर्मः भवति। अतः एतद् विषये एवं न मंतव्यं यत् अपशब्द ज्ञानेन या अपशब्द प्रयोगेण अधर्मः भविष्यति इति अन्यथा प्रयोग भूमिरेव नश्येत। एवमपि कश्चन विचारः अग्रेपि तत्र दत्तं वर्तते
यत् यादृशी अनादि परंपरा तत्र शब्दानां वर्तते तथैव अपशब्दानापि काचन अनादि परंपरा वर्तते। यतोहि तस्मिन् समये केवलं संस्कृत शब्दाः एव सृष्ट्यादौ प्रयुक्ताः वर्तन्ते, अन्ये भाषा शब्दाः तत्र न प्रयुक्ताः। एतस्मिन् विषये किमपि पुराणं कुत्रापि न प्राप्यते। अनेन ज्ञायते यथा संस्कृत शब्दाः तत्र सृष्टिकर्ता तत्र प्रतिपादिताः, तथैव अन्येपि भाषा शब्दाः अपि प्रयुक्ताः स्युः। अतएव ते पूर्वतः एतादृशं प्रसिद्धाः वर्तन्ते इति विषये तत्र यद्यपि तत्र लिखितं वर्तते यस्त्वेता स्वेच्छया संज्ञा एवं तत्र अस्ति कथयामि तावत्। तत्र एतस्मिन् विषये प्रतिपादितं वर्तते सम्यक्तया। तत्र पदमञ्जर्याम् अयं विषयः स्पष्टः। तत्र लिखितं वर्तते यत् एते सर्व शब्दाः तत्र पूर्वमपि प्रसिद्धाः आसन्, येषां प्रयोगः अत्र भवति तेन रूपेण। अनिदं प्रथमा शब्दाः साधवः परिकीर्ता एव शक्ति वैकल्या प्रमादालसतादिभिः अन्यथोच्चारिताः पुंभिरपशब्दाः इति ऋताः स्मार्तयञ्च ते साधूनर्थधीहेतवः स्मृताः। एवं रूपेण अत्र कथितं वर्तते। अनिदं प्रथमा नाम तत्र अनादयः शब्दाः साधवः परिकीर्ताः, अर्थात पूर्वं तत्र आदि शब्दाः साधु शब्दाः परिकीर्ते, किन्तु शक्ति वैकल्यात् प्रमादालस्य वशात् ते अभ्रंशेन उच्चरिताः वर्तन्ते इत्यपि वर्तते। अथ च एवं रूपमपि वर्तते यत् तेषां तत्र अनादिता चेत साधुत्वं संज्ञा शब्देषु का गति उच्यते नामकरणे गृह्योश निमश्रुते रूपेण अपि विचारः वर्तते। तन्नाम शब्दाः तेषां साधुत्व विषये विचारः स्यात् न वा स्यात् इत्यपि विचारः कश्चन समागतः, किन्तु तत्रैव लिखितं नासां प्रयोगे अभ्युदयः प्रत्यवायोऽपि वा भवेत् लाघवेनार्थबोधार्थं प्रयुज्यन्ते तु केवलम्। अर्थात ये भाषा शब्दाः सन्ति तेषां प्रयोगे अभ्युदयः नास्ति, प्रत्यवायो वा न भवेत्, प्रत्यवायोऽपि न भवति, लाघवेन अर्थबोधार्थं केवलं प्रयुज्यन्ते। अर्थात लाघवेन सामान्य रीत्या सहजेन बोधनाय ते अपशब्दाः अपि प्रयुज्यन्ते। तेषां प्रयोगे न च अभ्युदयः भवति न च तत्र प्रत्यवायः भवति। एवं रूपेण तत्र प्रतिपादितम्। अतएव तथा भाष्यकारेण कथितं यत् शब्देन समानायमर्थावगतो शब्देन अपशब्देन तत् धर्मनियमः क्रियते, शब्देनैव अर्थाविधेयः न अपशब्देन। एवं क्रियमाण अभ्युदयकारी भवति। तत्रापि एकः सन्देहः भवति यत् प्रायः विद्वज्जनाः अपि सामान्य व्यवहारे भाषा शब्दानां प्रयोगं कुर्वन्ति। तो शब्देनैव अर्थः अभिधेयः यत् अत्र एवकारः वर्तते ते तस्य का गतिः स्यात्। प्रायः वयमपि सर्वे व्यवहारे तत्र भाषा शब्दानाम् अर्थात् तत्र देशज भाषा शब्दानां प्रयोगं कुर्मः, संस्कृत शब्दानां तादृशं सर्वदैव प्रयोगं नैव कुर्मः। तेन किं स्यात्? एतस्मिन् विषये समाधानं करणीयं भवति। यत् यागादि विषये यत्र यागादि कर्म भवति तत्र तु शब्देनैव सर्वदा अर्थाभिधेयः। यतोहि यागादि यत् कार्यं तत्सर्वं तत्र कल्याणाय एव भवति समेषां। तत्र साधु शब्दानां प्रयोगे तत्र
सम्यक्तया तत्र यागस्य संपूर्तिः स्यात् भाषाशब्दानां प्रयोगे तत्र दोषः स्यात् इति कृत्वा तत्र भाषाशब्दानां प्रयोगः यागविषये नत्र नैव करणीयम्, अन्यत्र सामान्यव्यवहारे कर्तुं शक्यते। एवम् एतस्य तात्पर्यम्। अतएव केचन जनाः तत्र प्रतिज्ञाबद्धाः सन्ति यत् सर्वदा ते संस्कृतमेव वदन्ति, भाषाशब्दानां प्रयोगं नैव कुर्वन्ति, एवं रूपे दृश्यते। अस्तु, अयं विचारः किञ्चित् करणीयः आसीत् अद्य, अतएव अयं विचारः अत्र भवतां समक्षं प्रकटितः। अधुना तत्र विचारः वर्तते यत् प्रायः विचारः भवति यदा कश्चन अप्रसिद्धः शब्दः प्रयुज्यते तदा जनाः कथयन्ति अत्र अप्रयुक्तदोषः। अयं विचारः मन्ये भाष्यकारसमयेपि आसीत्। केचन एवं भूताः संस्कृतशब्दाः सन्ति येषां प्रयोगः तत्र अल्पीयान् वर्तते, तर्हि ते शब्दाः यदा अल्पीयान्, तो अल्पीयान् यः तेषां प्रयोगः तं दृष्ट्वा जनाः कथयन्ति एते अप्रयुक्ताः वर्तन्ते। यदा अप्रयुक्ताः वर्तन्ते तर्हि एतेषाम् अन्वाख्यानं न करणीयम्, यतोहि व्याकरणशास्त्रस्य सिद्धान्तः वर्तते प्रयुक्तानाम् अन्वाख्यानं न प्रयुक्तानां। तो ये अप्रयुक्ताः शब्दाः सन्ति तेषां तत्र अन्वाख्यानं कथं कुर्यात्? अतएव भगवान् तत्र भाष्यकारः तत्र एकं वार्तिकं स्वयमेव प्रयुक्ते, अस्त्यप्रयुक्तः, अप्रयुक्तः अस्ति एवं रूपेण तस्य व्याख्यानं स्वयमेव करोति। सन्ति वै शब्दाः अप्रयुक्ताः तद्यथा ऊषतेर चक्र पेच इति। पपाच पेचतु पेचु, पेचित पपक्थ, पेचित पपक्थ, तत्र पेचतु पेच। मध्यम पुरुष लिट लकार मध्यम पुरुष बहुवचन है। एवमेव ऊष इत्यत्र तथैव वर्तते। तदर्थ तेरतु तेरुः, दतर्थ तेरुः तेर। एवं रूपेण चकर्थ चक्रथु चक्र। एवं पेचित पपक्थ पेचतु पेच। एवं एते शब्दाः ये सन्ति लिट् लकारस्य मध्यम पुरुषस्य बहुवचनस्य एते शब्दाः वर्तन्ते। एतेषां प्रयोगः न दृश्यते, अतएव एते अप्रयुक्ताः वर्तन्ते इति कश्चन प्रश्नः भगवता भाष्यकारेण उपस्थापितः। तदा प्रश्नः भवति किमतो यत् सन्ति अप्रयुक्ताः। एते शब्दाः अप्रयुक्ताः सन्ति, भवन्तु नाम अप्रयुक्ताः, किन्तु शास्त्रेण तेषां संस्कारस्तु करणीय एव इति कृत्वा तेषां संस्कारः क्रियते। ते शब्दाः प्रयुक्ताः सन्तु अप्रयुक्ताः वा सन्तु इति मत्वा किमतो यत् सन्ति अप्रयुक्ताः इति कथनस्य तात्पर्यं वक्तुं शक्यते। तदा उच्यते एवं न, प्रयोगादि भवान् शब्दानां साधुत्वम् अध्यवस्यति य इदानीम् अप्रयुक्तः नामी साधवास्यु। अर्थात ये शब्दाः प्रयुक्ताः वर्तन्ते तेषाम् एव वैयाकरणाः साधुत्वं साधयन्ति, प्रकृति प्रत्यादि रूपेण तेषां ज्ञानं कुर्वन्ति। यदा एते शब्दाः साधवा तत्र अप्रयुक्ताः वर्तन्ते, प्रयुक्ताः न सन्ति, भवन्तु नाम ते साधवा, तथापि तेषां साधुत्वं न करणीयं स्यात्, तत्र प्रयोजनाभावात्। एवं रूपेण कश्चन तथा समाधानं कर्तुं शक्यते, तत्र कर्तुं शक्नोति। तो नामी साधवासि यदा प्रयुक्ताः सन्ति अर्थात् एतन्नामी साधवासि अर्थात् तेषां साधुत्वप्रकारः अपि न चिन्तनीयः इति कश्चन तत्र वक्तुं शक्नोति।
क्यों यतो ही भाष्यकारः पूर्वं कथितवान् लोकतः अर्थ प्रयुक्त शब्द प्रयोग शास्त्रेण नियमः धर्म नियमः किन्तु यदा लोके प्रयुक्ताः एव न सन्ति तेषां साधुत्व चिन्तनं कथं स्यात् इति विचार्य इत्थं भाष्यकारः उक्तवान्। तत्र पुनः अपि भाष्यकारः कथयति इदं तावद् विप्रतिषिद्धम् यदुच्यते सन्ति वै शब्दाः प्रयुक्ता इति। अर्थात भवतां यत् कथनं वर्तते तत् कथनं तत्र वदतो व्याघात दोष युक्तं वर्तते। कथमिति चेत् तत्र शब्दाः सन्ति वै शब्दाः इति भवन्तः कथयन्ति, पुनः कथयन्ति अप्रयुक्ताः तेषां प्रयोगः न वर्तते इति कथनं समीचीनं नास्ति। यदि सन्ति तर्हि प्रयुक्ताः वर्तन्ते, न सन्ति चेत् अप्रयुक्ताः वर्तन्ते। सन्ति अप्रयुक्ताः इति यत् कथनं तद् विरुद्ध कथनं वर्तते। यदि सन्ति न अप्रयुक्ताः अथ अप्रयुक्ताः न सन्ति एवं रूपेण प्रायः भवति। यथा खपुष्पाणि न सन्ति तर्हि न प्रयुञ्जन्ते, तेषां व्यवहारे प्रयोगः न भवति। किन्तु ये घटाः सन्ति घटानां व्यवहारोऽपि भवति। तथैव ते शब्दाः सन्ति तर्हि तेषां प्रयोगो भवति। चेत् ते शब्दाः न वर्तन्ते तर्हि तेषां प्रयोगोऽपि न वर्तते। सन्ति अप्रयुक्ता इति तत्तावत् विप्रतिषिद्धम् इति तत्र भगवतः कथनं वर्तते। प्रयुञ्जान एव खलु भवानाः सन्ति शब्दाः प्रयुक्तावति। तेषां शब्दानां भवान् प्रयोगमपि करोति एवमेव कथयन्ति ते शब्दाः सन्ति अप्रयुक्ता इति। अपि च भवान् तत्र प्रयोग विषये प्रमाण रूपः वर्तते। तो भवान् चेत् तादृशं शब्दं प्रयुङ्क्ते तर्हि ते शब्दाः प्रयुक्ताः स्वयमेव भवन्ति। पुनः भवान् कथं कथयति सन्ति शब्दाः प्रयुक्ताः इति विष्णिध तत्र तात्पर्यं हृदि निधाय भाष्यकारः कथयति कश्चेदानीम् अन्यः भवज्जातीयकः पुरुषः शब्दानां प्रयोगे साधु स्यात्। अत्र परिहास्येनापि वक्तुं शक्यते। अर्थात् भवत्सदृशः कश्चित् अन्यः तत्र शब्द प्रयोग विषये प्रमाण पुरुषः कः भवेत्। तो तादृशः प्रयोग विषये प्रमाण पुरुषः भवान् यथा शब्दानां प्रयोगं विदधाति तेन शब्दानां तत्र साधुत्वं तेषां प्रयोगधर्मिता स्वयमेव सिद्ध्यति इति तत्र तावत् भाष्यकारः कस्यचित् अन्यस्य पक्षमादाय इत्थं प्रतिपादितवान्। तत्रोच्यते नैतद् विप्रतिषिद्धम्। अर्थात् अस्माकं यत् कथनं वर्तते यत् शब्दाः सन्ति अप्रयुक्ताः इति तद् विप्रतिषिद्धं विपरीत कथनं नास्ति। सन्तीति तावत् ब्रूमः यदेतान् शास्त्रविदः शास्त्रेण अनुविदधते। अर्थात एते शब्दाः सन्ति अतएव कथयामः यत् एतेषां शब्दानां व्याकरण शास्त्रेण व्युत्पत्ति क्रियते। यथा पच धातोः तत्र लिट् लकारस्य मध्यम पुरुषस्य बहुवचने पेच इति रूपं त्रिप्लवनतरणयोः धातोः मध्यम पुरुषे तत्रैव लिट् लकारस्य मध्यम पुरुष बहुवचने तत्र तेर इति रूपम् एवं क्री धातोः लिट् लकार मध्यम पुरुष बहुवचने चक्र इति रूपं वस धातोः एवं रूपेण ऊष इति रूपम् एवं तत्र शास्त्रेण तेषाम् अनुसन्धानं भवति। तेन यदा शास्त्रेण एतेषां विचारः भवति व्युत्पत्तिः क्रियते रूपसाधनं भवति अतएव एते शब्दाः शास्त्रेण व्युत्पन्नाः वर्तन्ते अतएव सन्ति। अप्रयुक्ताः इति ब्रूमः इत्यस्य किं तात्पर्यम् यल्लोके एतेषां तस्मिन् तस्मिन् अर्थविशेषे प्रयोगः न भवति इति कृत्वा लोके अप्रयुक्ताः इति तत्र वर्तते। अर्थात्
एतेषां शब्दानां व्याकरणशास्त्रेण यद्यपि अनुसंधानं भवति किंतु अर्थ विशेषे तेषां प्रयोगः न भवति। तो अर्थ विशेषे प्रयोगाभावात् एते अप्रयुक्ताः इति कथ्यन्ते इति तात्पर्यम् एतस्य वर्तते। तो अप्रयुक्ता इति ब्रूमः यल्लोके अप्रयुक्ता इति यद्यपि उच्यते कश्चेदानीम् अन्यः भवज्जातीयः पुरुष शब्दानां प्रयोगे साधु स्यात् इति न ब्रूमः अस्माभिः प्रयुक्तः किन्तर्हि लोके अप्रयुक्ता इति। तस्यापि भगवान् भाष्यकारः समाधानं वदति यत् कश्चेदानीम् अन्यः भवज्जातीयः पुरुष शब्दानां प्रयोगे साधु स्यात् अर्थात् भवान् तत्र व्याकरणशास्त्रविद् वर्तते, व्याकरणशास्त्रस्य प्रयोगविषयमपि जानाति, साधुत्वविषयमपि जानाति, तर्हि भवदृशः जनाः यदा तेषां शब्दानां प्रयोगं विदधाति तर्हि तेषां शब्दानां साधुत्वं वर्तते, प्रयोगो भी वर्तते इति भवतः यत् कथनं वर्तते तदपि न उचितं वर्तते। कथं न ब्रूमः अस्माभिः प्रयुक्तः, यतोहि अस्माभिः तु तेषां शब्दानां प्रयोगः अपि क्रियते, अतः तेषां शब्दानां साधुत्वं विधीयते, किन्तु अतः अस्माभिः प्रयुक्ताः न सन्ति, किन्तर्हि लोके अप्रयुक्ताः सन्ति। अर्थात लोकव्यवहारे ते शब्दाः प्रयोग विषये अप्रसिद्धाः वर्तन्ते इति तात्पर्यम्। तदा कश्चन आक्षेपं कर्तुमर्हति, अयि भोः भवन्तः अपि लोके एव सन्ति, तो यदा लोके अप्रयुक्ता यत् कथनं यद् वर्तते ननु च भवानपि अभ्यन्तरः लोके, लोकस्य मध्ये भवानपि तिष्ठति। तो लोक घटकः कश्चन जनः चेतष्टन्तं शब्दं प्रयुङ्क्ते तर्हि लोक प्रयुक्तत्वं तस्य सिद्धं भवति। कथं लोके अप्रयुक्तः इति भवतः कथनं वर्तते इति कश्चन प्रश्नः भवितुमर्हति। तदा समाधानं वदति भाष्यकारः, अभ्यन्तरम् अहं लोके न तु अहं लोकः, अहं लोकस्य अभ्यन्तरे वर्ते किन्तु अहं लोकः नास्मि। एतस्य किं तात्पर्यम् आगतम्? तात्पर्यम् इत्थमस्ति, यथा लोके अर्थबोधनाय शब्दानां प्रयोगः भवति तो तेन रूपेण मया एते शब्दाः तत्र अर्थविशेषे न प्रयुक्ताः वर्तन्ते, अपितु स्वरूपेण एतेषां शब्दानां ज्ञानं क्रियते। यतो शब्दानां प्रयोग विषये द्विधा प्रवृत्तिः भवति। कीदृशी? पूर्वं तस्मिन् तस्मिन् अर्थविशेषे सः सः शब्दः प्रयुङ्क्ते अर्थबोधनाय, कदाचित् शब्दस्वरूपाय बोधनाय अपि तस्य शब्दस्य प्रयोगः भवति। यथा तत्र येषां बाह्यार्थः सर्वथा अप्रसिद्धः वर्तते, यथा खपुष्पम्, एवमेव तत्र बन्ध्यापुत्रः, एषु एतेषां शब्दानां या एवं भूतानां शब्दानां बाह्यार्थः प्रसिद्धः। तर्हि कमर्थम् उद्दिश्य एते शब्दाः प्रयुक्ताः स्युः? तर्हि तेषां शब्दस्वरूप बोधनाय तेषां शब्दानां प्रयोगः भवति। यथा व्याकरणशास्त्रेपि राम इति शब्दः तस्य प्रातिपदिक संज्ञा भवति अर्थवधातुर प्रत्यय प्रातिपदिक इत्यादि सूत्रेण, तेन अत्र राम शब्दः रामबोधनाय न प्रयुक्तः, राम शब्दस्वरूप बोधनाय प्रयुक्तः भवति। तो एवं शब्दानां प्रयोग विषये तत्र द्विधा प्रवृत्तिर्जायते। अत्र एते शब्दाः ये वर्तन्ते ते स्वस्वरूप बोधकत्वेन प्रयुक्ताः वर्तन्ते, अर्थ विशेषे न प्रयुक्ताः वर्तन्ते। लोके तावत् शब्दाः तत्र अर्थबोधनाय प्रयुक्ताः भवन्ति। शास्त्रे तत्र अर्थबोधनाय शब्दस्वरूप बोधनाय एव शब्दानां प्रयोगः, किन्तु लोके तावत् अर्थबोधनाय एव शब्दानां प्रयोगः। तो ये शास्त्रज्ञाः सन्ति ते शब्दस्वरूप बोधनाय अपि शब्द प्रयोगं कुर्वन्ति, अर्थबोधनाय अपि शब्दान् प्रयुञ्जन्ते।
अस्माद्धेतोः अत्र लोक इति कथनेन लोकव्यवहारे अर्थबोधनाय ये शब्दाः प्रयुञ्जन्ते त एव लोकप्रसिद्धाः शब्दाः कथ्यन्ते इति तात्पर्यं वर्तते एतस्याः पङ्क्तेः। अग्रे विचारः भवति अस्ति अप्रयुक्ति चेत नार्थे शब्द प्रयोगात्, अर्थात अस्ति अप्रयुक्तः इति यत् कथनं वर्तते तस्य तात्पर्यम् इदमेव यत् अर्थे शब्द प्रयोग न शब्द प्रयोग, अर्थे शब्द प्रयोग न शब्द प्रयोग, अर्थात अर्थ विशेषे शब्दानां प्रयोगः न भवति, अतएव अप्रयुक्तः अस्ति इत्युच्यते। अस्ति अप्रयुक्तः चेत् तन्ना किं कारणम् अर्थे शब्द प्रयोगात्, अर्थात अर्थे शब्दाः प्रयुज्यन्ते सन्ति चैषां शब्दानाम् अर्थाः येषु अर्थेषु प्रयुज्यन्ते। तात्पर्यं किम्? अर्थे शब्द प्रयोग, अर्थे शब्द प्रयोगात् इत्यस्य किं तात्पर्यम्? अर्थ विशेषे व्यवहाराय शब्द प्रयोगः भवति। यथा कमग्रीवाद् व्यक्ति विशेषः कश्चन अर्थः वर्तते तस्य बोधनाय घट शब्दस्य प्रयोगः भवति। एवं रूपेण तत्र पट विषयणे विषयके अर्थ पटार्थे तत्र पट शब्दस्य प्रयोगः भवति। तो अर्थे शब्द प्रयोग, अर्थे शब्दाः प्रयुज्यन्ते, अर्थात अर्थे पदार्थे तस्य बोधनाय व्यवहाराय शब्दानां प्रयोगः भवति। सन्ति चैषां शब्दानाम् अर्थाः येषु अर्थेषु प्रयुज्यन्ते एवं भूताः ये ते शब्दाः ये पूर्वं दर्शिताः ऊषतेरव चक्रपेच प्रभृतयः एतेषां शब्दानां किं ते अर्थाः प्रसिद्धाः वर्तन्ते येषु अर्थेषु एतेषां प्रयोगः भवेत् यतो हि ते अर्थाः न दृश्यन्ते अस्माद्धेतोः एते शब्दाः प्रयुक्ताः वर्तन्ते इति तात्पर्यं भवितुमर्हति। तदा उच्यते एवं न, यतो हि तत्र प्रयुक्तत्वमपि द्विधा वर्तते। कथं द्विधा वर्तते? कदाचित् शब्दानां प्रयोगस्तु भवति अर्थविशेषे, किन्तु तस्य शब्दस्य प्रयोगः न भवति, तद्भिन्नस्य शब्दस्य प्रयोगः भवति। प्रायः दृश्यते तस्य अर्थबोधनाय यः शब्दः भवतां देशे प्रसिद्धः तस्यैव अर्थस्य बोधनाय अन्यत्र देशे भिन्नः शब्दः प्रयुक्तः भवति। तो अतएव भवद्देशे प्रयुक्तः अर्थविशेषे शब्दः अन्यस्मिन् देशे सः अप्रसिद्धः भवति। एवमेव कदाचित् एवं भूतः शब्दः येषां तत्र प्रयोग विषये किञ्चित् काठिन्यम् अनुभूयते तर्हि तद् विषये कश्चित् अन्यः शब्दः प्रयुक्तः भवति। अतएव तस्य अर्थबोधनाय शब्दविशेषस्य प्रयोगसत्वात् कश्चित् अन्यः शब्दविशेषः न प्रयुज्यते इति वक्तुं शक्यते। अतएव अत्र वार्तिककारः कथयति अप्रयोगः प्रयोगान्यत्वात्, अप्रयोग खलु येषां शब्दानां न्यायः, येषां शब्दानाम् अप्रयोगः खलु न्यायः अर्थात् उचितः वर्तते। कथम् उचितः वर्तते? कुतः? प्रयोग्यान्यत्वात्, यद् एतेषां शब्दानाम् अर्थे अन्यान् शब्दान् प्रयुञ्जते, अर्थात् एतेषां शब्दानां ये अर्थाः तेषाम् अर्थपरिज्ञानाय यद्यपि एते शब्दाः ऊषतेर् प्रभृतयः न प्रयुञ्जन्ते किन्तु अन्ये शब्दाः प्रयुञ्जन्ते, तो तैः शब्दैः तादृशस्य अर्थस्य बोधः भवति। एतेषां शब्दानां तस्य अर्थस्य बोधना आवश्यकता एव न प्रतीयते इति कृत्वा एते शब्दाः तस्मिन् अर्थविशेषे अप्रसिद्धाः वर्तन्ते। यथा ऊष इति शब्दः, तो ऊष इति शब्दस्य कृते क्व यूयम् उषितः, अर्थात् अक्ता प्रत्ययेन तस्य अर्थस्य सम्प्राप्तिः दृश्यते। एवमेव तेर् इत्यस्य अर्थे क्व यूयम् तीर्णः, चक्र इत्यस्य अर्थे क्व यूयम् कृतवन्तः, पेच इत्यस्य अर्थे क्व यूयम् पक्वन्तः, अर्थात् तत्तवतु प्रत्ययाभ्यां ते अर्थाः लभ्यन्ते अस्माद्धेतोः
तत्र तप्रत्यान्तस्य शब्दस्य तवतु प्रत्यान्तस्य शब्दस्य प्रयोगः तस्मिन् विषये भवति। एतेषाम् ऊषतेरपेज इत्यादि शब्दानां प्रयोग विषये तत्र प्रयोगस्य आवश्यकता न भवति। एवं रूपेण कदाचित् समाधानं तथा भवितुमर्हति। इत्थं भगवता भाष्यकारेण अत्र समाहितम्। तत्र तात्पर्यं वर्तते यतो हि लोक व्यवहारः तत्र सारल्यं स्वीकरोति। कुत्र सारल्यं? यत्र सारल्यं वर्तते तस्यैव ग्रहणम् अधिकं भवति। एवं शास्त्र विषय प्रयोगेपि तथैव भवति। तर्हि तप्रत्यान्तस्य प्रयोग दृष्ट्या तवतु प्रत्यान्तस्य प्रयोग दृष्ट्या तिङन्तस्य लिट्लकार बहुवचन लिट्लकार मध्यम पुरुष बहुवचनस्य ऊष इति शब्दस्य तेर इति शब्दस्य चक्र इति शब्दस्य पेच शब्दस्य च काठिन्यम् अनुभूयते प्रयोक्त्रा अस्माद्धेतोः एतेषां सारल्येन प्रयोगस्य सत्त्वात् प्रयोगं विदधाति इति अत्र वक्तुं शक्यते। यद्यपि अत्र एकः तत्र विप्रतिपत्तिः आयाति। यतो हि लिट्लकारस्य प्रयोगः अनद्यतन परोक्ष भूतार्थे परोक्षानद्यतन भूतार्थे प्रयोगः भवति। अत्र तप्रत्यान्तस्य तवतु प्रत्यान्तस्य यः प्रयोगः भवति स तु सामान्य भूतार्थे तत्र अनद्यतनत्वमपि न गम्यते परोक्षत्वमपि न गम्यते। तर्हि कथम् एतेषां शब्दानां प्रयोगः भवितुमर्हति इति कश्चन प्रश्नः भवितुमर्हति। यदा ऊष इति कृते ऊषिताः एवमेव तेर् इत्यस्य कृते तेरणाः इत्यादि शब्दाः ये प्रयुज्यन्ते ते समानार्थकाः कथं सन्ति? भिन्नार्थकाः। यद्यपि केवलं भूतकालत्व दृष्ट्या तेषां सामान्य तत्र सामान्यार्थत्वं भवितुमर्हति, किन्तु पूर्णार्थः न प्रकटितः भवति तेन शब्देन। यतो हि ऊष शब्दः तेर शब्दः चक्र शब्दः पेच शब्दः एते समेऽपि शब्दाः परोक्षानद्यतन भूतार्थं कथयन्ति। एते केवलं भूतार्थं कथयन्ति, परोक्षत्वम् अनद्यतनत्वं च न कथयन्ति। तर्हि एतेषां समानार्थत्वं न जायते। किन्तु अत्र तत् ज्ञानाय एते पदान्तरसहिताः शब्दाः प्रयुञ्जन्ते। तो तेषां यतो हि शब्दानां तत्र पदान्तरसहिताः एते शब्दाः प्रयुज्यन्ते इति कृत्वा प्रयोगदृष्ट्या तादृशं स्वरूपम् आयाति। तात्पर्यम् इत्थं भवति, कदाचित् एतेषां शब्दानां प्रयोगः यः वर्तते तर्हि सामान्य भूतकाले समेऽपि भूतकालाः तत्र समाहिताः भवन्ति। सः भूतकालः अनद्यतनं वा भवेत् अनद्यतनो वा भवेत् अद्यतनो वा भवेत्, सामान्यभूतेषु समेषां तत्र स्थितिर्भवति। विशिष्ट कार्यबोधनाय तो तथा न भवितुमर्हति। यथा तत्र चेत् भवन्तः यूयं ह्यः कुत्र ऊषिताः यदा इत्थम् उच्यते तदा तु तस्यापि समाधानं भवति। अनदरभूतस्यापि ज्ञानं भवति, परोक्षस्यापि ज्ञानं भवति। यतो हि प्रश्नः भवति, यूयं ह्यः कुत्र ऊषिताः इति कथनेन तत्र ऊषिताः इति प्रयोगः ह्यः इत्यस्य प्रयोगः तस्यैव ज्ञानं भवति। यद्यपि ऊष इति कथनेन ह्यः इति प्रयोगं विनापि सः अर्थः गम्यते, किन्तु कदाचित्
लोके सामान्य दृष्ट्यापि प्रयोगः भवति इति कृत्वा अत्र तादृशः प्रयोगः कर्तुं शक्यते इति समाधानं कैयटः वदति। अग्रेपि भाष्यकारः समादधाति, यतो हि प्रश्नः भवति यदा एते शब्दाः प्रयुक्ताः वर्तन्ते तो एतेषां शब्दानाम् अप्रयुक्तत्वात् कथम् एतेषां तत्र साधुत्वं करणीयं भवेत्, किमर्थं तादृशः श्रमः क्रियेत एतेषां साधुत्वपरिज्ञानाय। ये शब्दाः प्रयुक्ताः सन्ति तेषां साधुत्वपरिज्ञानं करणीयं, ये शब्दाः अप्रसिद्धाः वर्तन्ते तेषां साधुत्वज्ञानं न करणीयं, तत्र श्रमः न करणीयः भवेत्, तत्र निरर्थकत्वात्। तर्हि कथम् एतेषां चिन्तनं भवेत्? यतोहि अस्माकं तत्र सिद्धान्तः वर्तते प्रयुक्तानाम् अन्वाख्यानो नाप्रयुक्तानां, यतोहि एते अप्रयुक्ताः अतः एतेषां तत्र न करणीयं साधुत्वं। तदा उच्यते एवं न अप्रयुक्ते दीर्घसत्रवत्। अप्रयुक्ते दीर्घसत्रवत् इत्यस्य किं तात्पर्यम्? तत्र श्रौतसूत्रेषु सत्रयागाः कथिताः सन्ति, दीर्घसत्राणि, येषां तत्र प्रयोगः शतवर्षं यावत्, सहस्रवर्षं यावत् प्रयोगः प्राची चलति। जनानाम् आयुः कीदृशी वर्तते? यः चिरं जीवति शतं जीवति। कलियुगे मनुष्याणाम् आधिक्येन 20+ आयुः भवति। तर्हि सहस्रवर्षात्मकः यः सत्रयागः वर्तते तस्य आयोजनं कथं कुर्यात् कश्चन कलियुगे यः जन्म गृहीतवान्। यतोहि तादृशी आयुरेव नास्ति, जन्मतः एव तत्र प्रवृत्तिर्न भवेत्। यदा सः योग्यः स्यात् तस्य सत्रयागस्य करणे समर्थः स्यात्, न्यूनतः सः 20 वर्षीयः भवेत्, 25 वर्षीयः वा स्यात्, 25 वर्षं यावत् तत्र तस्य अध्ययनकालं प्रचलति, अनन्तरं तत्र कार्यं कर्तुम् अर्हेत्। तर्हि यदा तेषां यागानाम् अनुष्ठाने सः कार्यदृष्ट्या समर्थः नास्ति तर्हि तेषां यागानाम् अध्ययनस्य का आवश्यकता वर्तते? अर्थात् दीर्घसत्रयागानां विधानाय यदा तस्य पार्श्वे समयः नास्ति, तादृशं सामर्थ्यं नास्ति, अतः तेषाम् अध्ययनमपि न करणीयम् इति प्रश्नः भवति। किन्तु तत्रापि तेषाम् अध्ययनं विधीयते वैदिकैः शास्त्रज्ञैः या तज्ज्ञान जिज्ञासुभिः। कथं क्रियते तत्रोच्यते। भगवान् भाष्यकारः सम्यक्तया प्रतिपादयति। अप्रयुक्ते दीर्घसत्रवत्, यद्यपि अप्रयुक्ताः अवश्यं दीर्घसत्रवत् लक्षेण अनुविधेयाः। अर्थात् यद्यपि अप्रयुक्ताः सन्ति अतः तेषां तत्र अन्वाख्यानं न करणीयम् इति न, अपितु अवश्यं दीर्घसत्रवत् लक्षणेन अनुविधेयाः। अर्थात् शास्त्रेण सूत्रेण येषां शब्दानां यथा साधुत्वं भवति तया रीत्या तेषां साधुत्वम् अवश्यमेव करणीयम्। यथा कथं? दीर्घसत्रवत्। तद् यथा दीर्घसत्राणि वार्षशतकानि वार्षसहस्रकाणि च न चाद्यते कश्चिदपि आहरति, केवलं ऋषि संप्रदायः धर्मः इति कृत्वा यागिकाः शास्त्रेण अनुविदधते। यतोहि तादृशकालस्य जीवनस्य अभावात् तेषां यागानाम् अनुष्ठानं यद्यपि न कर्तुं शक्यते, तथापि ये याज्ञिकाः सन्ति ये शास्त्रविषये तत्र
अस्माकं धर्मः एतेषां सर्वेषाम् अध्ययनमिति कृत्वा ये अध्ययनं कुर्वन्ति ते तेषां दीर्घसत्राणाम् आयोजनस्य यः विधिः, ये नियमाः, या च व्यवस्था समेषां सम्यक् अध्ययनं कुर्वन्ति। अतएव ये शब्दाः साधुशब्दाः वर्तन्ते, भवतु नाम तेषां प्रयोगः तादृशः प्रसिद्धः नास्ति, किन्तु शास्त्रेण तेषामपि संस्कारः उचितः, अतः समेषां शब्दानां संस्कारः करणीय एव इति भाष्यकारस्य आशयः। तेषाम् उपेक्षा नैव विधेयः। यथा दीर्घसत्राणाम् आयोजन सामर्थ्याभावादपि तेषाम् अध्ययनं शास्त्र परिपालनाय शास्त्र संरक्षणाय क्रियते, तथैव अप्रयुक्तानामपि शब्दानां तेषां साधुत्व परिज्ञानं करणीयमेव, भवतु नाम ते शब्दाः अप्रसिद्धाः प्रसिद्धाः वा, एतस्मिन् विषये ध्यानं न देयं, कदाचित् ते प्रसिद्धाः भवेयुः। अत्र प्रश्नः उदेति, यदा एतेषां दीर्घसत्राणाम् आयोजनं कदापि न भवितुमर्हति, तर्हि एतेषां तत्र अध्ययनं किं करणीयं? प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते इति कश्चन सामान्यः नियमः अत्रोच्यते। अत्र विचारद्वयम्। प्रथमं, यतोहि भगवान् भाष्यकारः पूर्वमेव कथितवान्, तत्र प्रयोजन आगम प्रयोजन आगमः प्रयोजनम् इति विषये, तत्र प्रयोजन विषये तत्र प्रयोजकत्वेन कथितः वर्तते। ब्राह्मणे निष्कारणो धर्मः षडङ्गो वेदोऽध्ययोगेश्चेति। तो ब्राह्मणस्य अयं धर्मः, सः समेषामपि वेदानां शास्त्राणां सम्यक् ज्ञानं कुर्यात्। ब्राह्मणे निष्कारणो धर्मः षडङ्गो वेदोऽध्ययोगेयः एव लिखितं वर्तते। तत्र दृष्टप्रयोजनं विनैव। निष्कारणं नाम इत्यस्य किं तात्पर्यं वर्तते? निष्कारणं नाम दृष्टप्रयोजनं विनैव समेषाम् अध्ययनं करणीयम्। अतएव तत्र वेदेऽपि तत्र ब्राह्मणभागे लिखितं वर्तते, विद्या वै ब्राह्मणमाजगाम, विद्या समां रक्षयिष्यति। यतोहि तत्र संरक्षणं समेषां वर्णानां तत्र परम्परातः प्राप्तं वर्तते। यद् ब्राह्मणाः समासां विद्यानां संरक्षणं कुर्वन्तु, ब्राह्मणाः सर्वे। क्षत्रियाः तत्र समाजस्य राष्ट्रस्य रक्षणं कुर्वन्तु, सम्पालनं कुर्वन्तु, सम्पोषणं कुर्वन्तु। वैश्याः तत्र सर्वाभिः सामग्रीभिः सम्पूर्णस्य राष्ट्रस्य सम्पूर्ण समाजस्य तत्र तेषां पालनं कुर्वन्तु। ये च अस्माकं शूद्राः सन्ति, ते स्वकर्मभिः समेषां तत्र संरक्षणं कुर्वन्तु। तो सर्वे सम्पूर्णानां विद्यानां, सम्पूर्णानां कर्मणां, सम्पूर्णानां व्यवहाराणाम् एतेषां संरक्षकाः सन्ति। एषा अस्माकं समाजस्य तत्र व्यवस्था वर्तते, तस्य एतादृशं स्वरूपं वर्तते। अतएव तेषां तत्र दृष्टप्रयोजनं विनैव तेषाम् अध्ययनं करणीयम्। अपि च अत्र एकोऽपि विषयः अन्यः, ऋषिसम्प्रदाय इति तत्र लिखितं वर्तते। ऋषिसम्प्रदायः इति मत्वा तेषाम् अध्ययनं करणीयं, तस्य सम्प्रदायस्य संरक्षणाय। अपि च एकः अपरोऽपि विचारः तत्र नागेशेन दत्तः वर्तते। वार्षशतकानि इत्यत्र वर्षशब्दः दिवसपरः इति कथयन्ति। अर्थात् वर्षपरं यथा श्रुत एव वा। एतस्य किं तात्पर्यम्? यत् वर्षशब्दः दिवसपरः यथा श्रुतं वा। एकस्यैव शब्दस्य एकः एव अर्थः कश्चन भवति चेत् तर्हि एतादृशं स्वरूपं कथं प्रदत्तं वर्तते यत् एते तत्र दिवसवाचकाः एते शब्दाः भवन्ति इति। अत्रोच्यते यत्
कदाचित् एतादृशः प्रयोगः तत्र भवति। तत्र समा मासा अहोरात्राः तुल्या ब्राह्मणचोदिताः इति तत्र गृह्यसूत्रे कथितं वर्तते। तो समा मासा अहोरात्राः तुल्याः इति ब्राह्मणग्रन्थे एवं रूपेण वर्तते। तथैव अत्र सहस्रसंवत्सरं तदायुषाम् असंभवान् मनुष्येषु अहानि वा अभिसंख्यात्वात् इति पूर्वमीमांसायाम् उक्तं वर्तते। यतोहि सहस्रसंवत्सरं तदायुषाम् असंभवात् मनुष्येषु कथम् एतेषां पालनं भवितुमर्हेत् इति पूर्वपक्षः मीमांसे समागतः। तत्र अहानि वा अभिसंख्यात्वात् अर्थात तत्र वर्षशब्देन दिनानामपि ग्रहणं कर्तुं शक्यते। अर्थात तत्र सत्ययुगे अथ च तत्र त्रेतायुगे तेषां तस्मिन् समये जनानाम् आयुष्यम् अधिकं भवति स्म। तो ते शतसंवत्सराणि वार्षशतकानि वार्षसहस्रकाणि तेषां तथा सत्रे यागस्य ते कर्तुं समर्थाः स्युः। तेषां तादृशस्य आयुषः सत्त्वात् अधुना कलियुगे कथं स्यादिति कृत्वा अत्र मीमांसायां तत्र विचारितं वर्तते यत् अत्र वर्षशब्दः दिनवाची भवति। तदा तदु भवितुमर्हति। यदा तत्र वर्षशतकानि इति कृत्वा तत्र सार्धमासत्रयस्य संकल्पः कर्तुं शक्नुयात्। यदा सहस्रदिनस्य क्रियते तथापि तत्र एवं रूपेण तत्र वर्षत्रयं सार्धवर्षत्रयं वा कृत्वा तस्य समाधानं कर्तुं शक्यते। एवं युगानुसारेणापि शब्दानां तत्र अर्थ भिन्नार्थः तत्र निर्धार्यते ऋषिभिः विद्वद्भिः शिष्टैः। तस्मात् हेतोः पूर्वमीमांसायाम् अत्र अहानि वा अभिसंख्यात्वात् एवं रूपेण पूर्वमीमांसायाः यत् सूत्रं वर्तते तत्र षष्ठाध्यायस्य तत्र सप्तमधिकरणस्य तृतीयं सूत्रं वर्तते। तत्र इत्थं रूपेण प्रतिपादितं वर्तते। तेन अत्र वर्षशब्दः दिवसस्वरूपी भवितुमर्हति यथा श्रुतमपि भवति एवं रूपेण तत्र समाहितम्। तो एवं तेषां विचारः यथा कुर्वन्ति अस्माकं ऋषितुल्याः आचार्याः कुर्वन्ति तथैव एतेषाम् अप्रयुक्तानां शब्दानामपि अध्ययनं करणीयं भवति। एवं समाधानं वर्तते। अनन्तरमपि एकं समाधानं भगवान् भाष्यकारः वदति सर्वे देशान्तरे अर्थात् एते शब्दाः ये सन्ति यतोहि अधुना तत्र शब्दानां प्रयोगपरिज्ञानाय केवलम् एकस्मिन् देशे एकस्मिन् प्रदेशे स्थित्वा कश्चन शब्दप्रयोगविषये ज्ञानं नैव कर्तुमर्हति। तदर्थं तस्य भूयान् प्रयत्नः तत्र करणीयः भवति। कस्य शब्दस्य कुत्र प्रयोगः कस्य शब्दस्य कुत्र प्रयोगः कः एवं भूतः शब्दः यस्य सर्वत्र तादृशः एव तस्मिन् अर्थे विशेषे प्रयोगः भवति। एतस्य परिज्ञानं कथं स्यात्। यश्च तत्र शब्द प्रयोग विषये ज्ञातुं वाञ्छति सः तत्र सर्वत्र गच्छेत्। अतएव तत्र चातुर्य विषये कथितं वर्तते यत् तत्र देशाटनं पंडित मित्र तत्र देशाटनं करणीयमस्ति। तो देशाटनेनापि तत्र ज्ञानं भवति क्षेत्रस्य शब्द प्रयोगस्य व्यवहारस्य। तो तदा ज्ञानेन भी शब्द ज्ञानं सम्यक् ज्ञायते। तो सर्वे देशान्तरे इति वार्तिकमस्ति। तत्र भगवान् भाष्यकारः वार्तिकं व्याख्याति सर्वे खल्वपि एते शब्दाः देशान्तरेषु प्रयुञ्जन्ते। अर्थात भिन्नेषु देशेषु तेषां शब्दानां तत्र तत्र प्रयोगः भवति। तदहि एकत्र स्थित्वा इत्थं न वक्तुं शक्यते यत् अयं शब्दः अप्रयुक्तः इति कथनं केवलं दुस्साहसं वर्तते, सत्साहसं नास्ति।
तदा उच्यते न चैव उपलभ्यन्ते कश्चन आक्षेपं विदधाति चेत् सर्वे देशान्तरे ते प्रसिद्धाः सन्ति तर्हि एते शब्दाः तत्र प्रयुक्तत्वेन कथं न दृश्यन्ते, तेषाम् उपलब्धि कथं न भवति प्रयोग रूपेण। तदा भाष्यकारः कथयति उपलब्धौ यत्नः क्रियताम्। उपलब्धि विषये तत्र कश्चन अधिकः श्रमः करणीयः भवति। कीदृशः श्रमः अस्माभिः कृतः स्यात्? तदा उच्यते ये सर्वे शब्द प्रयोग विषयाः ते सर्वे विषयाः अवलोकिताः ज्ञाताः यदा न भवेयुः तदा शब्दानां प्रयोग विषय ज्ञानं न भवितुम् अर्हति। तो तत्र शब्दानां प्रयोग विषयः कुत्र वर्तते? तदा कथयति भाष्यकारः महान् शब्दस्य प्रयोग विषयः। तो शब्दस्य प्रयोग विषयः महान् वर्तते, अर्थात् बहु आधिक्यं वर्तते। कथं? पूर्वं तत्र शब्द प्रयोगः यत्र यत्र भवति तत्र तत्र ज्ञानं करणीयं। कुत्र कुत्र भवति? सप्तद्वीपा वसुमती, एषा या पृथ्वी सा केवला तत्र भारतवर्ष रूपा एव नास्ति, एशिया द्वीप रूपा नास्ति, अपि तु सप्तद्वीपावती वसुमती। एषा वसुमती अर्थात एषा पृथ्वी सप्तद्वीपा वर्तते। सप्तद्वीपानि सन्ति यस्यां सा सप्तद्वीपा, अत्र सप्तद्वीपाः सन्ति। एवमेव भवतु नाम सप्तद्वीपा वसुमती इति कथनं केवलं मृत्युलोकस्य कृते वर्तते। एतदपेक्षयापि त्रयो लोकाः वर्तन्ते, तत्रापि शब्दानां प्रयोगविषयः भवति। अत्रापि च तत्र अस्माकं साहित्यमपि केवलं सामान्यं नास्ति, विशद् वर्तते साहित्यं। चत्वारो वेदाः सन्ति, सांगाः सरहस्याः। तो सांगाः अर्थात षडंग वेदाध्ययनं करणीयं भवति। ब्राह्मणेष्कारुण धर्म षडंगो वेदोध्ययोगेश्च, तत्र षडंगः कथितः वर्तते। छन्दः, व्याकरणं, ज्योतिषं, निरुक्तं, कल्पः, शिक्षा, एवं रूपेण तत्र षड् तत्र अंगाः वर्तन्ते। सांगाः सरहस्याः, सरहस्य इत्यस्य कथनस्य किं तात्पर्यम्? तो रहस्यं नाम उपनिषत्, उपनिषद् भागः वर्तते इति तत्र सरहस्यं, तत्र रहस्यः अर्थात् उपनिषत् सहितः इति कथनं वर्तते नागेशभट्टस्य। किन्तु अत्र किञ्चित् विचारणीयं वर्तते। यतोहि वेददृष्ट्या वेदस्य विषये तत्र उच्यते मंत्र ब्राह्मणो वेदनामधेयम्। तो मंत्र ब्राह्मणो वेदनामधेयम् इति उच्यते। तर्हि ये तत्र संहिता मंत्राः ते वेदपदवाच्याः, यः ब्राह्मणभागः सोऽपि वेदपदवाच्यः अनेन तत्र निश्चितं भवति। किन्तु या उपनिषद् भवति, यच्च आरण्यकं भवति, तत् किं वेदः नास्ति इत्यपि विवादः वर्तते। किन्तु संपूर्णोऽपि आरण्यकभागः ब्राह्मणभागे तत्र विद्यते। एवमेव यह उपनिषद भागः विशेष रूपेण तत्र याः उपनिषदः सन्ति ता अपि प्रायः ब्राह्मण भागे अथवा संहिता भागे वर्तन्ते। यथा तत्र ईशावास्योपनिषद् भवति, तद् यजुर्वेदस्य 40तमः अध्यायः वर्तते। एवमेव प्रायः याः उपनिषदः वर्तन्ते ताः काश्चन मंत्रभागस्य भागाः वर्तन्ते काश्चन तत्र ब्राह्मणस्य भागाः वर्तन्ते।
इति कृत्वा तेषामपि वेदत्वं भवति। फलतः सरहस्या इति कथनेन कस्य ज्ञानं स्यात्? तो रहस्यानां तर्केण अनुसंधानम, तो तर्केण यस्य विषयस्य तत्वस्य परिज्ञानं क्रियते तच्छास्त्रं रहस्यशास्त्रम्, अर्थात् अस्माकं यानि षट् शास्त्राणि सन्ति तानि भवितुमर्हन्ति। अतः सरहस्य, अतएव सांगोपांग वेदाध्ययनं करणीयम्। तो सांग इत्यनेन तु षडङ्गानि सन्ति, तेषां कथनं वर्तते। एवं तत्र उपांग इति दृष्ट्या अस्माकं यानि षट् शास्त्राणि, यथा सांख्यशास्त्रं, योगशास्त्रं, वैशेषिकशास्त्रं, न्यायशास्त्रं, पूर्वमीमांसाशास्त्रम्, उत्तरमीमांसाशास्त्रम्, एतानि षड् उपांगानि वेदस्य सन्ति। अतएव सांगाः सरहस्याः अर्थात् सशास्त्राः, तत्रापि वेदाः ते बहुधा भिन्नाः सन्ति। 100 अवर्ध्युशाखाः, अर्थात् यजुर्वेदस्य तत्र 100 माने एकाधिकं शतम्, 100 शतमात्रं न, 100 हिंदी भाषा में 101। तो अब तत्र यजुर्वेद शाखा सन्ति। तत्र यजुर्वेद इति कथनेन यद्यपि तत्र कृष्णयजुर्वेदः, शुक्लयजुर्वेदः, कृष्णयजुर्वेदस्यापि अनेकाः शाखाः पूर्वम् आसन्, शुक्लयजुर्वेदस्यापि अनेकाः शाखाः आसन्। साम्प्रतं तु तत्र केवलं शुक्लयजुर्वेदस्य शाखाद्वयमेव उपलभ्यते, काण्डशाखा, वाजस्नेयशाखा। एवं कृष्णयजुर्वेदस्यापि तत्र काश्चन एव शाखाः उपलभ्यन्ते। सहस्रवर्त्मा सामवेदः, सामवेदस्य तत्र सहस्राधिकसहस्र संख्याकाः तत्र शाखाः आसन्। 21 वाह्वृच्यम्, वाह्वृच्यं नाम ऋग्वेदः, ऋग्वेदस्य तावत् 21। तत्र अथर्ववेदस्य 9 शाखाः आसन्। एवं तत्र वैदिक विचारः। अनन्तरं तत्र वाकोवाक्यं, वाकोवाक्यम् इत्यस्य किं तात्पर्यम्? वाकोवाक्यम् इत्यस्य तत्र प्रदीपकारः कथयति, वाक्योवाक्य शब्देन प्रत्युक्त रूपः ग्रन्थः उच्यते। अर्थात् यत्र तर्कशास्त्रं, यत्र विशेष रूपेण तर्काणां कथनं भवति, यथा आन्वीक्षिकी वार्ता एवं रूपेण तत्र आन्वीक्षिकी इत्यस्य तात्पर्यं भवति। एवं इतिहासः, पुराणं, वैदिकं इत्येतावान् शब्दस्य प्रयोगविषयः। एवं भूतः प्रयोगस्य शब्दानां प्रयोगस्य विषयः वर्तते। तो एतावन्तं शब्दस्य प्रयोग विषयम् अननुनिशम्य, अर्थात एते शब्दस्य ये प्रयोग विषयाः भवन्ति, एतेषां सर्वेषां शब्द प्रयोग विषयाणां ज्ञानं विनैव, तेषाम् अनुसन्धानं विनैव चेत् भवन्तः कथयन्ति सन्ति अप्रयुक्ताः तु इति कथनं केवलं साहसमात्रं वर्तते, अर्थात विचार्य कथनं नास्ति। अतः एते शब्दाः प्रयुक्ताः सन्ति, नवा सन्ति। एतद्विषये विचार करणे भवान् समर्थः न भवितुमर्हति, भवता एतत् कथनं साहसमात्रमेव। एवं रूपेण अत्र प्रतिपादितम्। अग्रेपि एतत् अत्र विचारः भवति, किन्तु समयः सञ्जातः इति कृत्वा अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।